श्रीकालभैरव सहस्रनामस्तोत्रम्। अस्य श्रीभैरव सहस्रनामस्तवराजस्य महादेव ऋषिः अनुष्टुप् छन्दः। श्रीभैरवो देवता मम सर्वोपद्रव शान्त्यर्थे मम सर्वकार्यसिद्ध्यर्थे श्रीभैरवदेवता प्रीत्यर्थे जपे विनियोगः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः भूतावासो भूतपतिर्भूरिदो भूरिदक्षिणः भूताध्यक्षो भूधरेशो भूधरो भूधरात्मजः भूपतिर्भास्करी भीरुर्भीमो भूतिर्विभूतिदः भूतो भूकम्पनो भूमिर्भौमो भूताविभावकः भगनेत्रो भवो भोक्ता भूदेवो भगवानभिः भस्मप्रियो भस्मसायी भस्मोद्धूलितविग्रहः भर्गः शुभांगो भव्यश्च भूतवाहनसारथिः भ्राजिष्णुर्भोजनं भोक्ता भिक्षुर्भक्तिजनप्रियः भक्तिगम्यो भृङ्गिरीटिर्भक्त्या वेदितविग्रहः भूतचारी निशाचारी प्रेतचारी भयानकः भावात्मा भूर्भुवो लक्ष्मीर्भानुर्भीमपराक्रमः पद्मगर्भो महागर्भो विश्वगर्भाः स्वभूरभूः भूतलो भुवनाधीशो भूतिकृद्भान्तिनाशनः भूतिभूषितसर्वाङ्गो भूषयो भूतवाहनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रविघ्ननिवारणः क्षान्तः क्षुद्रः क्षेत्रपश्च क्षुद्रुघ्नः छवियः क्षमी क्षोभणो मारणस्तम्भी मोहनो जृम्भणो वशी क्षेपणः क्षान्तिदः क्षामः क्षमा क्षेत्रं क्षरोक्षरः कंकालः कालसमनः कलाकाष्ठातनुः कविः कालः कराली कंकाली कपाली कमनीयकः कालकालः कृत्तिवासाः कपर्दी कामशासनः कुबेरबन्धुः कामात्मा कर्णिकारप्रियः कविः कामदेवः कामपालः कामी कान्तः कृतागमः कल्याणः प्रकृतिः कल्पः कल्पादिः कमलेक्षणः कमण्डलुधरः केतुः कालयोगी त्वकल्मषः करणं कारणं कर्ता कैलासपतिरीश्वरः कामारिः कश्यपो नादी किरीटी कौशिकस्तथा कपिलः कुशलः कर्ता कुमारः कल्पवृक्षकः कलाधरः कलाधीशः कालकण्ठः कपालभृत् कैलासशिखरावासः क्रूरः कीर्तिविभूषणः कालज्ञानी कलिघ्नश्च कम्पितः कालविग्रहः कवची कञ्चुकी कुण्डी कुण्डली कर्यकोविदः कालभक्षः कलङ्कारी किङ्किणीकृतवासुकिः गणेश्वरश्च गौरीशो गिरीशो गिरिबान्धवः गिरिधन्वा गुहो गोप्ता गुणराशिर्गुणाकरः गम्भीरो गहनो गोसा गोमान्मन्ता मनोगतिः श्रीशो गृहपतिर्गोप्ता गौरो गव्यमयः खगः गणग्राही गुणाग्राही गगनो गह्वराश्रयः अग्रगण्डेश्वरो योगी खट्वाङ्गी गगनालयः अमोघो मोघफलदो घण्टारावो घटप्रियः चन्द्रपीडश्चन्द्रमौलिश्चित्रवेशश्चिरन्तनः चतुर्षयश्चित्रबाहुरचलश्छिन्नसंशयः चतुर्वेदश्चतुर्बाहुश्चतुरश्चतुरप्रियः चामुण्डाजनकश्चक्षुश्चलचक्षुरचञ्चलः अचिन्त्यमहिमाचिन्त्यश्चराचरचरित्रगुः चन्द्रसञ्जीवनश्चित्र आचार्यश्चतुर्मुखः ओजस्तेजोद्युतिधरो जितकामो जनप्रियः अजातशत्रुरोजस्वी जितकालो जगत्पतिः जगदादिरजो जातो जगदीशो जनार्दनः जननो जनजनमादिर्रार्जुनो जन्मविज्जयी जन्माधिपो जटिर्ज्योतिर्जन्ममृत्युजरापहः जयो जयारी ज्योतिष्मान् जनकर्णो जगद्धितः जमदग्निर्जलनिधिर्जटिलो जीवतेश्वरः जीवितान्तकरो ज्येष्ठो जगन्नाथो जनेश्वरः त्रिवर्गसाधनस्तार्क्षस्तरणिस्तन्तुवर्धनः तपस्वी तारकस्त्वष्टा तीव्रश्चात्मनि संस्थितः
तपनस्तापनः सन्तुष्टश्चात्मयोनिरतीन्द्रियः उत्तकारस्तिमिरः तीव्रानन्दस्तनु न पातु अन्तर्हितस्तमिस्रस्तेजस्तेजोमयस्तुतिः तरुस्तीर्थङ्करस्त्वष्टा तत्त्वं तत्त्वविदुत्तमः तेजोराशिस्तुम्बेणस्त्वतिथिरातिथिप्रियः आत्मयोगसमान्मातस्तीर्थदेवशिलामयः स्थानदः स्थापितः स्थाणुस्थविष्टः स्थविरः स्थितः त्रिलोकेशः त्रिलोकात्मा त्रिशूलः त्रिदशाधिपः त्रिलोचनः त्रैवेद्यः त्रिवर्गस्थः त्रिवर्गदः दूरस्रवाद्दुष्कृतघ्नो दुर्धर्षो दुःसहोदयः दृढपारी दृढो देवो देवदेवोऽथ दुन्दुभः दीर्घायुधो दीर्घतपो दक्षो दुःस्वप्ननाशनः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरासदः दमो दमयिन्ता दातो दाता दानन्दयाकरः दुर्वासार्दिर्देवकार्यो दुर्गेयो दुर्भगोदयः दण्डिताहो दानवारिर्देवेन्द्रस्त्वरिमर्दनः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामन्त्रो देवासुरमहाश्रयः देवाधिदेवो देवर्षि देवासुरवरप्रदः देवासुरेश्वरो देव्यो देवासुरमहेश्वरः सर्वदेवमयो दण्डो देवसिंहो दिवाकरः दम्भो दम्भो महादम्भो दम्भकृद्दम्भमर्दनः दर्पघ्नो दर्पदो दत्तो दुर्जयो दुरतिक्रमः देवनाथो दुराधर्षो दैवज्ञो देवचिन्तकः दक्षारिर्देवपालश्च दुःखदारिद्र्यहारकः अध्यात्मयोगनिरतो धर्मशत्रुधनुर्धरः धनाधिपो धर्मचारी धर्मधनवाधनागमः ध्येयोग्रधुर्यो धात्रीशो धर्मकृद्धर्मवर्धनः ध्यानाधारो धनन्धेयो धर्मपूज्योऽथ धुर्जटिः धर्मधामा धनुर्धन्यो धनुर्वेदो धरातिपः अनन्तदृष्टिरानन्दो नियमो नियमाश्रयः नलो नलो नागभुजो निदाद्यो नीललोहितः अनादिमध्यनिधनो नीलकण्ठो निशाचरः अनघो नर्तको नेता नियतात्मा निजोद्भटः ज्ञानन्नित्यप्रकाशात्मा निवृत्तात्मा नदीधरः नीतिः सुनीतिरुन्मत्तो नुत्तमस्त्वनिवारितः अनाधिनिधनोऽनन्तो निराकारो नभो गतिः नित्यो नियतकल्याणो नगयोनिश्रेयसालयः नक्षत्रमालिनाकेशो नागहारः पिनाकधृक् न्यायनिर्वाहको न्यायो न्यायगम्यो निरञ्जनः निवारणज्ञविज्ञानो नरसिंहो निपातनः नन्दी नन्दीश्वरो नग्नो नग्नब्रह्मधरो नरः धर्मदो निरहङ्कारो निर्मोहो निरुपद्रवः निष्कण्टकः कृतानन्दो निरव्याजो व्याजमर्दनः अनघो निष्कलो निष्ठो नीलग्रीवो निरामयः अनिरुद्धस्त्वनाद्यन्तो नैकात्मा नैककर्मकृत् नगरेता नगी नन्दीद्यतानन्दधनवर्धनः योगी वियोगी खट्वाङ्गी खड्गी शृङ्गी खरीगरी रागी विरागी संरागी त्यागी गौरी वराङ्गदी डमरू मरुकव्याघ्र हस्ताग्रश्चन्द्रखण्डभृत् ताण्डवाडम्बररुचिरुण्डमुण्डनपण्डितः परमेश्वरः पशुपतिः पिनाकी पुरशासनः पुरातनो देवकार्यः परमेष्ठिपरायणः पञ्चविंशतितत्त्वज्ञः पञ्चयज्ञप्रभञ्जनः पुष्करञ्च परब्रह्म पारिजातः परात्परः प्रतिष्ठितः प्रमाणज्ञः प्रमाणं परमन्तपः पञ्चब्रह्मसमुत्पत्तिः परमात्मा परावरः पिनाकपाणिः प्रांशुश्च प्रत्ययः परमेश्वरः प्रभाकरः प्रत्ययश्च प्रणवश्च पुरञ्जयः पवित्रपाणिः पापारिः प्रतापार्चिरपान्निधिः पुलस्त्यः पुलहोगस्त्यो पुरुहूतः पुरुष्टुतः पद्माकरः परञ्ज्योतिः परापरफलप्रदः परापरज्ञः परदः परशत्रुः परम्पदः पूर्णः पूरयिता पुण्यः पुण्यश्रवणकीर्तनः पुरन्दरः पुण्यकीर्तिः प्रमादी पापनाशनः परशीलः परगुणः पाण्डुरागपुरन्दरः
परार्थवृत्तिः प्रभवः पुरुषः पूर्वजः पिता पिङ्गलः पवनः प्रेक्षः प्रतप्तः पूषदन्तः परमार्थगुरुः प्रीतः प्रीतिमांश्च प्रतापनः पराशरः पद्मगर्भः परः परपुरञ्जयः उपद्रवः पद्मकरः परमार्थैकपण्डितः महेश्वरो महादेवो मुद्गलो मधुरो मृदुः मनः साई महायोगी महाकर्मा महौषधम् महर्षिः कपिलाचार्यो मृगव्याधो महाबलः महानिधिर्महाभूतिर्महानीतिर्महामतिः महाहृदो महागर्तो महाभूतो मृतोपमः अमृतांशो मृतवपुर्मरीचिर्महिमालयः महातमो महाकायो मृगबाणार्पणो मलः महाबलो महातेजो महायोगी महामनः महामायो महासत्त्वो महानादो महोत्सवः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः उन्मत्तकीर्तिरुन्मत्तो माधवी नमितो मतिः महाशृङ्गो मृतो मन्त्रो माङ्गल्यो माङ्गलप्रियः अमोघदण्डो मध्यस्थो महेन्द्रो मोघविक्रमः अमेयोरिष्टमथनो मुकुन्दस्त्वमयाचलः मातामहो मातरिस्वमणिपूरो महाशयः महाश्रयो महागर्भो महाकल्पो महाधनुः मनो मनोजवो मानी मेरुमेद्यो मृदो मनुः महाकोशो महाज्ञानी महाकालः कलिप्रियः महाबटुर्महात्यागी महाकोशो महागतिः शिखण्डी कवची शूली जटी मुण्डी चकुण्डली मेखली कंचुकी खड्गी माली मायी महामणिः महेश्वासो महीभर्ता महावीरो महीभुजः मखकर्ता मखध्वंसी मधुरो मधुरप्रियः ब्रह्मसृष्टिर्ब्रह्मवीर्यो बाणहस्तो महाबली कालरूपो बलोन्मादी ब्रह्मण्यो ब्रह्मवर्चसी बहुरूपो बहुमायो ब्रह्मा विष्णुशिवात्मकः ब्रह्मगर्भो बृहद्गर्भो बृहज्योतिर्बृहत्तरः बीजाध्यक्षो बीजकर्ता बीजांगो बीजवाहनः ब्रह्म ब्रह्मविदो ब्रह्म ब्रह्मज्योतिर्बृहस्पतिः बीजबुद्धि ब्रह्मचारी ब्रह्मण्डो ब्राह्मणप्रियः युगादिकृद्युगावर्तो युगाध्यक्षो युगापः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्ग्यो यज्ञवाहनः योगाचार्यो योगगम्यो योगी योगश्च योगवित् योगांगो योगसारंगो यक्षो युक्तिर्यमो यमी रौद्रो रुद्रऋषिराहुरुचिर्त्वं रणप्रियः अरोगो रोगहारी च रुधिरो रुचिरांगदी लोहिताक्षो ललाटाक्षो लोकदो लोककारकः लोकबन्धुरलोकनाथो लक्षणज्ञोऽथ लक्षणः लोकमायो लोककर्ता लौल्यो ललित एव च वरीयान् वरदो वन्द्यो विद्वान् विश्वामरेश्वरः वेदान्तसारसन्दोहो वीतरागो विशारदः विश्वमूर्तिर्विश्ववेद्यो वामदेवो विमोचकः विश्वरूपो विश्वपक्षो वागीशो वृषवाहनः वृषाङ्कोऽथ विशालाक्षो विश्वदीप्तिर्विलोचनः विलोको विश्वदृग्विश्वो विजितात्मालयः पुमान् व्याघ्रचर्मधरो वाङ्गे वाङ्मयैकविधिर्विभुः वर्णाश्रमगुरुर्वर्णी वरदो वायुवाहनः विश्वकर्मा विनीतात्मा वेदशास्त्रार्थतत्त्ववित् वसुर्वसुमना व्यालो विरामो विमदः कविः विमोचकश्च विजयो विशिष्टो वृषवाहनः विद्येशो विबुधो वादी वेदांगो वेदविन्मुतिः विश्वेश्वरो वीरभद्रो वीरासनविधिर्विराट् व्यवसायो व्यवस्थानः वीरचूडामणिर्वरः वालखिल्यो विश्वदेहो विरामो वसुदो वसुः विरोचनो वरुरुचिर्वेद्यो वाचस्पतिर्गतिः विद्वत्तमो वीतभयो विश्रुतिर्विमलोदयः वैवस्वतो वसिष्ठश्च विभूतिर्विगतज्वरः विश्वहर्ता विश्वगोप्ता विश्वामित्रो द्विजेश्वरः विश्वोत्पत्तिर्विश्वसहो विश्वावासो वसुस्रवाः विश्वरूपो वज्रहस्तो विपाको विश्वकारकः वृषदर्शो व्यासकल्पो विसल्पो लोकशल्यहृत् विरूपो विकृतो योगी विरिञ्चिर्विष्टरस्रवाः अव्यक्तलक्षणो व्यक्तो व्यक्ता व्यक्तो विशाम्पतिः
विबुद्धोग्रकरो वेदो विश्वगर्भो विचक्षणः विषमाक्षो विलोमाक्षो वृषभो वृषवर्धनः वित्तप्रदो वसन्तश्च विवस्वान् विक्रमोत्तमः वेद्यो वैद्यो विश्वरूपो विविक्तो विश्वभाजनं विषयश्चो विविक्तश्चो विद्याराशिर्वियत्प्रियः शिवः सर्वः सदाचारः शम्भुरीशान ईश्वरः श्रुतिधर्मान संवादी सहस्राक्षः सहस्रपात् सर्वज्ञः सर्वदेवश्च शङ्करः शूलधारकः सुशरीरः स्कन्दगुरुः श्रीकण्ठः सूर्यतापनः ईशानो निलयः स्वस्ति सामवेदस्तथर्ववेद नीतिः सुनीतिः श्रद्धात्मा सोमः सोमतरः सुखी सोमपामृतपः सौम्यः सूत्रकारः सनातनः शाखो विशाखो सम्भाव्यः सर्वतः सर्वगोचरः सदाशिवः समावृत्तिः सुकीर्तिः छिन्नसंशयः सर्वावासः सदावासः सर्वायुधविशारदः सुलभः सुब्रतः शूरः शुभाङ्गः शुभविग्रहः सुवर्णाङ्गः स्वात्मशत्रुः शत्रुजिच्छत्रुतापनः शनिः सूर्यः सर्वकर्मा सर्वलोकप्रजापतिः सिद्धः सर्वेश्वरः स्वस्ति स्वस्तिकृत् स्वस्ति भूस्वधा वसुर्वसुमना सत्यः सर्वपापहरो हरः सर्वादिः सिद्धिदः सिद्धः सत्त्वावासश्चतुष्पथः संवत्सरकरः श्रीमान् शान्तः संवत्सरः शिशुः स्पष्टाक्षरः सर्वहारी संग्रामः समराधिकः इष्टो विशिष्टः शिष्टेष्टः सुभदः सुलभायनः सुब्रह्मण्यः सुरगणो सुशरण्यः सुधापतिः शरण्यः शाश्वतः स्कन्दः शिपिविष्टः शिवाश्रयः संसारचक्रभृत्सारः शङ्करः सर्वसाधकः शस्त्रं शास्त्रं शान्तरागः सविता सकलागमः सुवीरः सत्पथाचारः षड्विंशः सप्तलोकधृक् सम्राट् सुवेशः शत्रुघ्नो सुरशत्रुः शुभोदयः समर्थः सुगतः शक्रः सद्योगी सदसन्मयः शास्त्रनेत्रं मुखं श्मश्रु स्वाधिष्ठानं षडाश्रयः अभूः सत्यपतिर्वृद्धः समनः शिखिसारथिः सुप्रतीकः सुवृद्धात्मा वामनः सुखवारिधिः सुखानीडः सुनिष्पन्नः सुरभिः सृष्टिरात्मकः सर्वदेवमयः शैलः सर्वशस्त्रप्रभञ्जनः शिवालयः सर्वरूपः सहस्रमुखनासिका सहस्रबाहुः सर्वेषां शरण्यः सर्वलोकधृक् इन्द्रेशः सुरसव्यासः सर्वदेवोत्तमोत्तमः शिवध्यानरतः श्रीमान् शिखिः श्रीचण्डिकाप्रियः श्मशाननिलयः सेतुः सर्वभूतमहेश्वरः सुविशिष्टः सुराध्यक्षः सुकुमारः सुलोचनः सकलः स्वर्गतः स्वर्गः सर्गः स्वरमयः स्वनः सामगः सकलाधारः सामगानप्रियः शुचिः सद्गतिः सत्कृतिः शान्तः सद्भूतिः सत्परायणः शुचिस्मितः प्रसन्नात्मा सर्वशस्त्रमृताम्बरः सर्वावासः स्तुतस्त्वष्टा सत्यव्रतपरायणः श्रीवल्लभः शिवारम्भः शान्तभद्रः सुमानसः सत्यवान् सात्विकः सत्यः सर्वजिच्छ्रुतिसागरः सहस्रार्चिः सप्तजिह्वः सप्तवारमुनीश्वरः संसारसारथिः शुद्धः शत्रुघ्नः शत्रुतापनः सुरेशः शरणं शर्म सर्वदेवः शताङ्गतिः सद्धृतो वृतसिद्धिश्च सिद्धिदः सिद्धिसाधनः शान्तबुद्धिः शुद्धबुद्धिः स्रष्टास्तोतास्तव प्रियः रसज्ञः सर्वसारज्ञः सर्वसत्त्वावलम्बनः स्थूलः सूक्ष्मः सुसूक्ष्मश्च सहस्राक्षः प्रकाशकः सारमेयानुगः शुभ्रूः प्रौढबाहुः सहस्रदृक् गृहात्मको रुद्ररूपे वषट्स्वरमयः शशि आदित्यः सर्वकर्ता च सर्वायुः सर्वबुद्धिदः संहृष्टस्तु सदा पुष्टो घुर्घुरो रक्तलोचनः पादुका सिद्धिदः पाता पारुष्य विनिषूदनः अष्टसिद्धिर्महासिद्धिः परः सर्वाभिचारकः भूतवेतालघाती च वेतालानुचरो रविः कालाग्निः कालरुद्रश्च कालादित्यः कलामयः कालमाली कालकण्ठस्त्र्यम्बकस्त्रिपुरान्तकः सर्वाभिचारी हन्ता च तथा कृत्या निषूदनः
आंत्रमाली घंटमाली स्वर्णाकर्षणभैरवः फलश्रुतिः नाम्नां सहस्रं दिव्यानां भैरवस्य महात्मनः मया ते कथितं देवी रहस्यं सर्वकामदं भैरवस्य वरारोहे वरं नाम सहस्रकं पठते पाठयेद्यस्तु शृणुयात्सु समाहितः न तस्य दुरितं किञ्चिन्न मारी भयमेव च न च भूतभयं किञ्चिन्न रोगाणां भयं तथा न पातकाद् भयं चैव शत्रुतो न भयं भवेत् मारी भयं चोरभयं नाग्निव्याघ्रादिजं भयम् औत्पातिकं महाघोरं पठतो यो विलीयते दुःस्वप्नजे राजभये विपत्तौ घोरदर्शने स्तोत्रमेठत् पठेद्विद्वान् सर्वदुःखौघनाशनं सर्वप्रशममायाति सहस्रपरिकीर्तनात् एककालं द्विकालं वा त्रिकालमथवा निशि पठेद्यो नियताहारः सर्वसिद्धि च विन्दति भूमिकामो भूतिकामा षण्मासं च जपेत् सुधीः प्रतिकृत्या विनाशार्थं जपेत् त्रिशतमुत्तमं मासत्रयेण सर्वेषां रिपूणामन्तको भवेत् मासत्रयं जपेद्देवी निशि निश्चलमानसः धनं पुत्रान् तथा दारान् प्राप्नुयान्नान्न संशयः महाकारागृहे बद्धः पिशाचैः परिवारितः निगडैः शृङ्खलाभिश्च बन्धनं परमं गतः पठेद्देवी दिवारात्रौ सर्वान् कामान् न वापुनुयात् शतमावर्तनाद्देवी पुरश्चरणमुच्यते यं यं कामयते कामं तं तं प्राप्नोति निश्चितं सत्यं सत्यं पुनः सत्यं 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 पुनः पुनः सर्वकामः प्रदो देवी भैरवः सर्वसिद्धिदः सत्कुलीनाय शान्ताय ऋषये सत्यवादिना स्तोत्रदानासु प्रहृष्टो भैरवो भून्महेश्वरः श्री उड्डामरे तंत्रे उमामहेश्वर संवादे कालभैरव सहस्रनाम स्तोत्रम संपूर्णम। प्रिय दर्शकों, इस दिन इस स्तोत्र को श्रवण करने से सभी प्रकार की सिद्धियां प्राप्त होती हैं, सभी संकट दूर होते हैं और आपके जल्दी कार्य सिद्ध होते हैं। आप इसका पाठ अवश्य श्रवण करें और हमारे चैनल को भी सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव।